गच्छति विदातं प्रीतमात्मानं देवः प्रकृते स्वयं शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्वारभद्राढ्या पारिषद्या परशतं विघ्नं निघ्नं सर्वं विश्वत्सर्वतमाश्रये हरिः ॐ तत्सत् श्री गोविन्द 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 अस्य श्री भगवतः महापुरुषस्य श्री महाविष्णुवराज्ञया प्रवर्धमानस्य आद्यब्रह्मणः द्वितीयवराह्ते श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शिखार्धे मेरोः दक्षिणदिग्भागे अस्मिन् वर्तमान इदव्यावहारिक प्रभवादिषष्ट्याः संवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे दक्षिणायने हिमवन्त ऋतौ पुष्यमासे शुक्लपक्षे द्वितीयां वासरः भौमवासरे पुष्यमी नक्षत्रयुक्तायां आश्लेषा नक्षत्रयुक्तायां शुभ नक्षत्र शुभ योग शुभकरण एवं गुण विशेषेण विशिष्टायां अस्यां शुभतिथौ अस्य यजमानस्य अल्लं गोत्रोद्भवस्य अल्लं रामुडु नामधेयस्य धर्मपत्नीं अरुणानाम्नीः चिरञ्जीविनः वेङ्कटेश नामधेयस्य श्रावणी नाम्नीः सह कुटुम्बस्य अतिरथ महारथ गोत्रोद्भवस्य कार्तिक बाबु नामधेयस्य धर्मपत्नीं स्वप्ना नाम्नीः चिरञ्जीविनः ऋथौ नामधेयस्य सह कुटुम्बस्य आदिनोल्ल गोत्रोद्भवस्य बिल्लकंटि चंद्रशेखर राव नामधेयस्य धर्मपत्नीं पावनी नाम्नीः चिरञ्जीविनः वर्षिता नाम्नीः ऋत्विक् नामधेयस्य सह कुटुम्बस्य नागुल्ल गोत्रोद्भवस्य चटमोनि वेंकटय्य नामधेयस्य धर्मपत्नीं नागम्म नाम्नीः चिरञ्जीविनः चटमोनि शिवकृष्ण नामधेयस्य सह कुटुम्बस्य मुनिगुलकुल गोत्रोद्भवस्य कोम्मिडि कृष्णारेड्डी नामधेयस्य धर्मपत्नीं मंजुला नाम्नीः चिरञ्जीविनः कोम्मिडि श्रीजयन्त रेड्डी नामधेयस्य गौतम नंदन रेड्डी नामधेयस्य यजमानस्य बोन्दम्म नाम्नीः सह कुटुम्बस्य मुदनोल्ल गोत्रोद्भवस्य देन्दी वेंकट रेड्डी नामधेयस्य धर्मपत्नीं ज्योति नाम्नीः चिरञ्जीविनः देन्दी यशवंत रेड्डी नामधेयस्य धर्मपत्नीं अखिला नाम्नीः चिरञ्जीविनः देन्दी प्रणीत कुमार रेड्डी नामधेयस्य श्रीचंदना नाम्नीः सह कुटुम्बस्य शेर्पल्ली गोत्रोद्भवस्य चिंतकायल श्रीनिवास नामधेयस्य धर्मपत्नीं लावण्या नाम्नीः चिरञ्जीविनः तेजस्विनी नाम्नीः कार्तिक नामधेयस्य यजमानस्य बालस्वामी नामधेयस्य धर्मपत्नीं लक्ष्मम्मा नाम्नीः सह कुटुम्बस्य मुदनोल्ल गोत्रोद्भवस्य देन्दी राजा रेड्डी नामधेयस्य धर्मपत्नीं संध्या नाम्नीः यजमानस्य कौसल्यम्म नाम्नीः सह कुटुम्बस्य रेट्टेल्ल गोत्रोद्भवस्य चिलुपूरी सुमंत रेड्डी नामधेयस्य धर्मपत्नीं ऋषिका नाम्नीः सह कुटुम्बस्य चिरुगुनोल्ल गोत्रोद्भवस्य चीमर्ल विष्णुवर्धन रेड्डी नामधेयस्य धर्मपत्नीं निर्मला नाम्नीः चिरञ्जीविनः वंशीधर रेड्डी नामधेयस्य शशीधर रेड्डी नामधेयस्य सह कुटुम्बस्य पिंडलिकुल गोत्रोद्भवस्य कंदिकोंड पांडुरंगय्य गुप्ता नामधेयस्य धर्मपत्नीं नागराजम्मा नाम्नीः चिरञ्जीविनः कंदिकोंड किशोर कुमार नामधेयस्य धर्मपत्नीं लक्ष्मी नाम्नीः कंदिकोंड किरण कुमार नामधेयस्य धर्मपत्नीं वनजा नाम्नीः कंदिकोंड साई कृष्ण नामधेयस्य धर्मपत्नीं सविता नाम्नीः चिरञ्जीविनः वैष्णवी नाम्नीः मणिकंठा नामधेयस्य साई कुलवंत नामधेयस्य नागशन्मुख नामधेयस्य श्रीवर्धन नामधेयस्य कार्तिकेय नामधेयस्य सह कुटुम्बस्य जानपद गोत्रोद्भवस्य पोलिशेट्टी पेद्दवीरय्य नामधेयस्य धर्मपत्नीं राजपुल्लम्म नाम्नीः पोलिशेट्टी प्रसाद नामधेयस्य धर्मपत्नीं ज्योति ममता नाम्नीः पोलिशेट्टी साईराम नामधेयस्य धर्मपत्नीं प्रशांति नाम्नीः सह कुटुम्बस्य अंदेपाल गोत्रोद्भवस्य कौकुंट्ल वेणुगोपाल रेड्डी नामधेयस्य धर्मपत्नीं सरिता रेड्डी नाम्नीः चिरञ्जीविनः शशिकिरण रेड्डी नामधेयस्य वनिता रेड्डी नाम्नीः यजमानस्य कौकुंठ कृष्णा रेड्डी नामधेयस्य धर्मपत्नीं भाग्यम्म नाम्नीः
सह कुटुम्बस्य पशुपालगोत्रोद्भवस्य तिम्माजिपीठ लक्ष्मीनारायणनामधेयस्य धर्मपत्नीं हिमबिन्दुनाम्नीः चिरञ्जीविनः हेमन्तकुमारनामधेयस्य राजेश्वरी नाम्नीः सह कुटुम्बस्य पुनगशिलगोत्रोद्भवस्य नामा वेङ्कटेश्वर्लु गुप्तानामधेयस्य धर्मपत्नीं नामा सन्ध्यानन्दिनी नाम्नीः चिरञ्जीविनः नामा वेङ्कटविश्वक्नामधेयस्य सह कुटुम्बस्य सानगुणगोत्रोद्भवस्य विष्णुकेशवनामधेयस्य धर्मपत्नीं वेङ्कटवासवी नाम्नीः चिरञ्जीविनः विन्धानाम्नीः सह कुटुम्बस्य